इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। कृषिमन्त्री शिवराज सिंह चौहानः अद्य नवदिल्ल्यां भारतस्य द्वयोः जीनोम सम्पादितयोः तण्डुलप्रकारयोः ICAR इत्यनेन विमोचनं कृतवान्। केन्द्रीय गृहमन्त्री अमितशाहेन सबलं प्रोक्तं यत् जनैः संस्कृतभाषाध्ययनम् अभ्यासश्च करणीयः, यतो हि भारतस्य सर्वमपि ज्ञानं संस्कृतभाषायामेव निहितं वर्तते। रक्षानुसन्धान विकास संगठनेन DRDO इत्यनेन मध्यप्रदेशस्य श्योपुर परीक्षणस्थलात् समतापमण्डलीय वायुयानपद्धत्याः प्रथमोड्डयन परीक्षणं साफल्यपूर्वकं समाचरितम्। भारत निर्वाचनायोगः शीघ्रमेव एकीकृत प्राविधिकमञ्चत्वेन ECI NET इत्येतस्य चलदूरभाषीय तन्त्रांशस्य अनावरणं करिष्यति। प्रथमस्य विश्व दृश्यश्रव्य मनोरञ्जन शिखर सम्मेलनस्य वेव्स इत्यस्य अद्य मुम्बय्यां समापनं भविष्यति। अपि च 25-द्विसहस्रतमाब्दीया खेलो इंडिया युवक्रीडा बिहारस्य पटनायां पाटलिपुत्र खेलपरिसरे भव्यसमारोहपूर्वकम् अद्य समारब्धा। अथ वार्ताः विशदीकृत्य। कृषिमन्त्री शिवराज सिंह चौहानः अद्य नवदिल्ल्यां भारतस्य द्वयोः जीनोम सम्पादितयोः तण्डुलप्रकारयोः ICAR इत्यनेन विमोचनं कृतवान्। आयोजनं सम्बोधयन् मन्त्री अवदत् यत् अद्य भारतस्य कृते ऐतिहासिकः दिवसः अस्ति। एतयोः प्रकारयोः उत्पादनव्ययः न्यूनी भविष्यति। देशे तण्डुलानाम् उत्पादनं च वर्धिष्यते इति सः अवदत्। उत्पादन बढ़ेगा, किसान को फायदा है। केवल किसान को फायदा नहीं है, जनता को भी फायदा है। बढ़ती हुई आबादी को अगर पूरी तरह से पोषण सुरक्षा देनी है, खाद्य सुरक्षा देनी है, तो उत्पादन बढ़ाना पड़ेगा। उत्पादन बढ़ेगा तो अपने आप लागत भी घटेगी, पानी भी बचेगा, मीथेन गैसों का उत्सर्जन कम होगा तो पर्यावरण भी बचेगा। अंगोलायाः राष्ट्रपतिः जोआओ मैनुअल गोंकाल्वेस लोरेंको इत्यमुना प्रोक्तं यत् भारत अंगोला देशौ द्विपक्षीय सम्बन्धानां संवर्धनार्थं प्रतिबद्धौ स्तः। अद्य नवदिल्ल्यां भारत अंगोला व्यापार मञ्चोपरि तेन प्रोक्तं यत् भारतस्य सामान्यौषधीषु विशेषज्ञता वर्तते। उपस्थित जनसमूहं सम्बोधयन् केन्द्रीय विदेश राज्यमन्त्री कीर्तिवर्धन सिंहः प्रोक्तवान् यत् भारत अंगोला देशयोः द्विपक्षीय सम्बन्धः जीवन्तोर्जा क्षेत्रे आधारितः वर्तते। Our bilateral relations are underpinned by a vibrant energy partnership, and bilateral trade between our two countries has been growing and reached $4.2 billion in the 2023 and 24 period. Angola is now the 123rd member of the International Solar Alliance, and the Government of India has approved a line of credit of $200 million for further strengthening our defense and security cooperation. केन्द्रीय गृहमन्त्री अमितशाहेन अद्य प्रोक्तं यत् जनैः संस्कृतभाषाध्ययनम् अभ्यासश्च करणीयः, यतो हि भारतस्य सर्वमपि ज्ञानं संस्कृतभाषायामेव निहितं वर्तते। सः अवदत् यत् संस्कृतभाषा जगतः समाह्वानानां समाधानाय मार्गदर्शनं कर्तुं शक्नोति। गृहमन्त्री नवदिल्ल्यां संस्कृतभारत्या आयोजितानाम् 8,100 संस्कृतसम्भाषणशिबिराणां समापनकार्यक्रमं सम्बोधयन् एवम् उक्तवान्। संस्कृतभाषायाः महत्त्वं बोधयन् श्री शाहः अवदत् यत् संस्कृतभाषा अधिकांशभाषाणां जननी अस्ति। सः अवदत् यत् देशे संस्कृतस्य प्रचारार्थं सर्वकारः कार्यं कुर्वन् अस्ति। संस्कृत एक प्रकार से भारत की आस्था है, हमारी परंपरा है, ये सत्य है, नित्य है, सनातन। इसके साथ साथ ज्ञान और ज्ञान की ज्योति दोनों एक प्रकार से संस्कृत में ही समाहित है। अस्माकं संवाददात्रानुसारं संस्कृतभारत्या अप्रैल मासस्य 23 दिनाङ्कादारभ्य मई मासस्य 3 दिनाङ्कपर्यन्तं राष्ट्रिय राजधान्याम् 8,100 संस्कृतसम्भाषणशिबिराणाम् आयोजनं विहितम्। एतेषु शिबिरेषु 25,000 जनाः भागं गृहीत्वा संस्कृतभाषाम् अधीतवन्तः।
अस्मिन् कार्यक्रमे दिल्ल्याः मुख्यमन्त्री रेखा गुप्ता, दिल्ली भाजपाध्यक्षः वीरेन्द्र सचदेवा, दिल्ली विश्वविद्यालयस्य च कुलपतिः प्रोफेसर योगेश सिंहः, संस्कृतभारत्याः गणमान्यजनाः च उपस्थिताः आसन्। रक्षानुसन्धान विकास संगठनेन DRDO इत्यनेन ह्यः मध्यप्रदेशस्य श्योपुर परीक्षणस्थलात् समतापमण्डलीय वायुयानपद्धत्याः प्रथमोड्डयन परीक्षणं साफल्यपूर्वकं समाचरितम्। उत्तरप्रदेशस्य आगरायाम् एरियल डिलीवरी अनुसन्धान विकास प्रतिष्ठानेन निर्मितः अयं वायुपोतः 17 किलोमीटरमितं यावदौन्नत्ये इंस्ट्रूमेंटल पेडोल इत्यस्य साहाय्येन प्रक्षिप्तः। रक्षामन्त्री राजनाथ सिंहेन सफलोड्डयनार्थं DRDO संगठनाय शुभकामनाः प्रकल्पिताः। तेनोदीरितं यत् एषा प्रणाली भारतस्य भूम्यवलोकनस्य अन्वीक्षणक्षमतायाश्च अद्वितीयरूपेण दृढीकरणं करिष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन AIR चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य वायुसेना प्रमुखेन एयर चीफ मार्शल AP सिंहेन सह तस्य आवासे मिलितवान्। पहलगामे आतंक्याक्रमणात् परं भारत पाकिस्तानयोः सीम्नि अतिक्रममुद्दिश्य मेलनमिदं सुसम्पन्नम्। पहलगाम आतंक्याक्रमणानन्तरम् एकस्मिन् घटनाक्रमे पाकिस्तानदेशाय गुप्तसूचना प्रदानार्थम् अमृतसरे पञ्जाबारक्षिदलेन 2 आरोपिणौ निगृहीतौ। तत्र पलक शेर मसीहः अपरः सूरज मसीहः इत्येतौ आरोपिणौ वर्तेते। एतयोः उपरि आरोपः वर्तते यत्तौ अमृतसरे स्थितानां विमानपत्तनानां सैन्यप्रतिष्ठानानां च संवेदनशील सूचनां गुप्ततया प्रसारितवन्तौ। वरिष्ठारक्षिसूत्रानुसारं प्रारम्भिकान्वेषणे तयोः सम्बन्धः पाकिस्तानदेशस्य गुप्तचरैः सह सम्प्राप्तः। अधिकारिणाम् अभिमतं वर्तते यत् अन्वेषणस्य अनवरतत्वात् इतोपि गूढरहस्यानाम् उद्घाटनं भवितुमर्हति। निर्वाचनायोगः शीघ्रमेव एकीकृत प्राविधिक मञ्चत्वेन ECI NET इत्येतस्य चलदूरभाषीय तन्त्रांशस्य अनावरणं करिष्यति। अनेन निर्वाचन सम्बन्ध गतिविधयः हितधारकाः एकस्मिन्नेव स्थाने प्राप्तुमर्हन्ति। आयोगेन एकस्मिन् वक्तव्ये कथितं यत् वन स्टॉप प्लेटफॉर्म ECI NET इत्येतस्य निर्वाचनायोगस्य 40 चलदूरभाषीयतन्त्रांशानाम् एकीकरणं पुनर्संरचनं च करिष्यति। एतत् उपयोगकर्तानुकूलं प्राविधिक फलकं मतदातृभिः सह निर्वाचनाधिकारिभ्यः, राजनैतिकदलेभ्यः, अन्येभ्यः हितधारकेभ्यश्च निर्मीयते। ECI NET इत्यस्मिन् उपयोगकर्तारः आकर्षकं सरलं चानुभवं प्राप्स्यन्ति। अस्योद्देश्यं वर्तते यत् उपयोगकर्तॄणां विविधानुप्रयोगाणां संग्रहणभारं दूरी भवेदिति। प्रथमस्य विश्व दृश्य श्रव्य मनोरञ्जन शिखर सम्मेलनस्य वेव्स इत्यस्य अद्य समापनं भविष्यति। 4 दिवसीयस्य आयोजनस्य अन्तिमदिने चलच्चित्र निर्माणस्य कार्यशाला, सांस्कृतिक कार्यक्रमाश्च मुख्याकर्षणं भविष्यन्ति। गुरुवासरे आरब्धस्यास्य आयोजनस्य उद्घाटनं प्रधानमन्त्रिणा नरेन्द्र मोदिना विहितम्। पद्मश्री सम्मानेन सम्मानितस्य प्रसिद्ध योगसाधकस्य स्वामी शिवानंद बाबा वर्यस्य ह्यः वाराणस्यां निधनम् अभवत्। सः 88 आसीत्। प्रधानमन्त्री नरेन्द्र मोदी, मुख्यमन्त्री योगी आदित्यनाथः च शिवानंद बाबा वर्यस्य देहावसाने शोकं प्रकटितवन्तौ। उत्तराखण्डस्य चमोली मण्डले अद्य प्रातः बद्रीनाथधाम्नः पवित्रद्वारं पारम्परिकरीत्या समुद्घाटितम्। अनेन सहैव उत्तराखण्डस्य 4 अपि तीर्थस्थलानि केदारनाथ, गंगोत्री, यमुनोत्री, बद्रीनाथादयः तीर्थयात्रिणां कृते दर्शनार्थम् उद्घाटितानि सन्ति। IPL इत्येतस्यां क्रिकेट स्पर्धा मालिकायाम् अद्य कोलकाता नाइट राइडर्स राजस्थान रॉयल्स दलयोः मध्ये कोलकाता नगरस्य ईडेन गार्डेन्स क्रीडाङ्गणे द्वन्द्वं सम्प्रति प्रचलति। अद्य अन्यस्मिन् द्वन्द्वे पंजाब किंग्स दलं लखनऊ सुपर जायंट्स दलं धर्मशालायां सायं 7:30 सम्मुखीकरिष्यति। 25-2000 खेलो इंडिया युवक क्रीडा स्पर्धा मालिका बिहारे पटनायां पाटलिपुत्र खेल परिसरे भव्य समारोह पूर्वकम् अद्य समारब्धा। इति वार्ताः।